श्रीसुब्रह्मण्यषट्कं कार्तिकेयं सुब्रह्मण्यं पार्वतीप्रियनन्दनं सर्वदोषं हरं देवं तं गुहं प्रणमाम्यहं कार्तिकेयं सुब्रह्मण्यं पार्वतीप्रियनन्दनं सर्वदोषं हरं देवं तं गुहं प्रणमाम्यहम् शरणागतमातुरमादिजितं करुणाकरकामदकामहतम् शरकाननसम्भव चारुरुचे परिपालय तारकमारकमा हरसारसमुद्भव हैमवती करपल्लवलालितकम्रतनो मुरवैरिविरिञ्चिमुदुम्बनिदे परिपालय तारकमारकमा गिरिजासुततारकभिन्नगिरे सुरसिन्धुतनुजसुवर्णरुचे शिरजातशिखानलवाहन हे परिपालय तारकमारकमा जयविप्रजनप्रियवीरनमो जय भक्तजनप्रियभद्र जय नमः जयशाकविशाखकुमार नमः परिपालय तारकमारकमा पुरतो भव मे परितो भव मे पतिमे भगवन् भव रक्षगतिं वितराजिषु मे विजयं भगवन् परिपालय समान मां सरसीरुहचारु विलोचनया निरुपाधिकया निजबालतया परिपालय तारकमारकमा ಷಣ್ಮುಖ ಷಟ್ಕಮಿದಂ ನಮತಾಮಪಿ ಪಠತುಖಟ್ಕಿ ನಮತಿನಂದನಿಂದು ನ ಶ್ರೀ ಸುಬ್ರಹ್ಮಣ್ಯ ಷಟ್ಕಂ ಸಂಪೂರ್ಣಂ ಸುಬ್ರಹ್ಮಣ್ಯ ಷಟ್ಕಂ ಇಷ್ಟ ಆದಲ್ಲಿ ಲೈಕ್ ಮಾಡಿ ಶೇರ್ ಮಾಡಿ ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡುವುದನ್ನು ಮರೆಯಬೇಡಿ ಧನ್ಯವಾದಗಳು श्री सुब्रह्मण्यकरावलम्बनस्तोत्रं हे स्वामिनाथ करुणाकरदीनबन्धो श्रीपार्वतीशमुखपङ्कजपद्मबन्धो श्रीशादिदेवगणपूजितपादपद्मा वल्ली सनाथ मम देहि करावलम्बं देवादिदेवनुतदेवगणादिनाता देवेन्द्रवन्द्यमृदुपङ्कजमञ्जुपादा देवर्षि नारदमुनीन्द्र सुगीतकीर्ते वल्ली मम देहि करावलम्बम् नित्यान्नदाननिरता किलरोगहारिं तस्मत्प्रदानपरिपूरितभक्तकामा श्रुत्यागमप्रणववाच्यनिजस्वरूपा वल्ली सनातमम देहि करावलम्बं क्रौञ्चा पाशादिशस्त्रपरिमण्डितदिव्यपाणे पाषादिशस्त्रपरिमण्डितदिव्यपाणे श्रीकुण्डलीशध्रुततुण्डशिकीन्द्रवाहा वल्ली देहि करावलम्बं देवादिदेवरतमण्डलमद्य वेद्या देवेन्द्रपीठनगरं दृढचापहस्तं शूरं निहत्य सुरकोटिभिरीड्यमाना वल्ली सनाथमम देहि करावलम्बम् हारादिरत्नमणियुक्तकिरीटहारा केयूरकुण्डलसत्कवचाभिरामा हे वीरतारकजयाग्मरबृन्दवन्द्या वल्ली सनाथमम देहि करावलम्बं पञ्चाक्षरादिमनुमन्त्रितगाङ्गतोयैः पञ्चामृतैः प्रमुदितेन्द्रमुकैर्मुनीन्द्रैः पट्टाभिषिक्तहरियुक्तपरासनात वल्लीसनाथ मम देहि करावलम्बम् श्रीकार्तिकेयकरुणामृतपूर्णदृष्ट्या कामादिरोगकलुषिकृतदुष्टचित्तं भक्त्वा तु मामवकलादरकान्तिकान्त्या वल्ली सनाथमम देहि करावलम्बम् सुब्रह्मण्यकरावलम्बं पुण्यम्य पठन्ति द्विजोत्तमः ते सर्वे मुक्तिमायान्ति सुब्रह्मण्यप्रसादतः सुब्रह्मण्यकरावलम्बमिदं प्रातरुत्ताय य पठेत् कोटिजन्मकृतं पापं तत्क्षणदेव नश्यति ಸುಬ್ರಹ್ಮಣ್ಯ ಕರಾವಲಂಬ ಸ್ತೋತ್ರಂ, ಇಷ್ಟ ಆದಲ್ಲಿ ಲೈಕ್ ಮಾಡಿ ಶೇರ್ ಮಾಡಿ ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡುವುದನ್ನು ಮರೆಯಬೇಡಿ ಧನ್ಯವಾದಗಳು